नमः। श्री ग्रामदेवता श्री शल्यभ्यः देव्याः प्रीत्यर्थं श्री शक्तिविनायकः देव्याः प्रीत्यर्थं श्री हनुमान् देवताभ्यो नमः प्रीत्यर्थं श्री ध्वजस्तम्भदेव्याय नमः प्रीत्यर्थं श्री विमानकलशावाहां प्रीत्यर्थं शत्रूणाध्यान्तभूम्यां दशदिव्य मनोदबाधाभवद्रप्रियोः उन्मादप्रियोः हलाप्रियोः रुद्रहारिप्रियोः वीरभद्रप्रियोः गणपतिप्रियोः रणसिंहप्रियोः भैरवप्रियोः मार्जानप्रियोः मान्द्रपतिप्रियोः मान्द्रादिकालिप्रियोः अशिवट्टप्रियोः त्रयोदशी सन्यपादः अष्टचन्द्र कुल्म वच्च शूद्रप्रियोः असुचन्द्रकालिप्रियोः गुरुनाथ मार्जाला तन्तुष सुमूह मूषक उलूक देवता श्री शल्यभ्यः देव्याः आलय नूतन अष्टबन्धन महाकुम्भाभिषेकाणाम् आधारबिन्देः हरिद्रा सुमगत्वाय नमः। ॐ ह्रीं उमाग्नी नमः। ॐ उमाग्नी नमः। ॐ षण्मुखं नमः। ॐ देवी नमः। ॐ सुन्दर्यै नमः। ॐ भुवनेश्वरी नमः। ॐ एकाक्षरे नमः। ॐ एकनायकी नमः। ॐ षोडशोक्षपरे नमः। ॐ शङ्करवनाय नमः। ॐ मनोहरे नमः। ॐ पराशक्ते नमः। ॐ वामनासने नमः। ॐ योगयोगं नमः। ॐ अमित्राहार्यारूप नमः। ॐ सर्वमङ्गलाय नमः। ॐ भक्तप्रियाय नमः। ॐ महाशक्ति नमः। ॐ महाभाग नमः। ॐ महाशक्ति नमः। ॐ भद्रकाली नमः। ॐ स्वासने नमः। ॐ पुराणिने नमः। ॐ पुण्यरूपणे नमः। ॐ ब्रह्मशक्ति नमः। ॐ वेदगर्भाय नमः। ॐ ब्राह्मणप्रियाय नमः। ॐ सुभस्ती नमः। ॐ अनुरूपं नमः। ॐ बहुरूपं नमः। ॐ अम्बिकाय नमः। ॐ कामनन्दाय नमः। ॐ।